अथ भाग्यसूक्तम् अथवा प्रातः सूक्तम् ऋग्वेदसंहितायां सप्तमं मण्डलम् एकचत्वारिंशं सूक्तम् ओ प्रातरग्निं प्रातरिन्द्रगुङ्हवामहे प्रातर्मितुरा वरुणा प्रातरश्विना प्रातर्भगम् भूषणम् ब्रह्मणस्पतिम् प्रातः सोममुतरुदरगुङ्हुबेमा ओम् प्रातर्जितम् भगमुग्रगुङ्हुवेम वयम् पुत्रमदितेर्ज्यो विधर्ता आधरश्चिद् यम् मन्यमानास्तु रश्चिद् राजा चिद्यम् भगम् भक्षीत्याह भगप्रणेदर्भगसत्यराधो भगेमाम् धियमुदवाददन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रनृभिर्नृवन्तः स्याम उतेदानीम् भगवन्तः श्यामोत प्रपित्व उत मध्ये अह्नाम् उतोदितामघवन् सूर्यस्य वयम् देवानाम् सुमतौ श्याम भग एव देवास्तेन वयम् भगवन्तः श्याम तम् त्वा भग सर्व इज्जोहवीति तनो भगपुर एता भवेह समध्वरायोशो नमं शुचये पदाय अर्वाचीनम् वसुमिदम्भगं नो रथमिवाश्वाजिन आवहन्तु अश्वावतीर्गोमतिर्ना उषाशो वीरवतीः सदमुच्छन्तु भद्राः घृतम् दुहाना विश्वतः प्रपीता यूयम् पात स्वस्तिभिः सदा नः ॐ मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानोबधीः पितरम् मोतमातरं मानः प्रियास्तन्वो रुद्ररीरिघः यो मामग्ने भागिनम् सन्तमथा भागम् चिकीर्षते अभागमग्ने तम् कुरु मामग्ने भागिनम् कुरु स्वाहा ओम के तनये मन गोखु मानो अश्वे घुरीघा मनो वीरान रुद्रभा सदमित्वा हवा महे ओम शांति शांति शान्देः अथ ऋग्वेदस्य अष्टमे मण्डले दुःस्वप्नघ्नम् सूक्तम् आदित्याः देवता आदित्योशः महापङ्क्तिः छन्दः ॐ महिमो महतामवो वरुणमित्रदाशुषे यमादित्या अभिद्रुहो रक्षथानेमघम् नषदनेहसो व ऊ॒तयः सुऊतयो व विदादेवा अघनामादित्यासो अपाकृतिम् पक्षावयो वयो यथोपरिभ्यस्मे शर्म यच्छतानेहसो ब ऊ॒तयः सुऊतयो व्यस्मे अधिशर्म तत्पक्षा वयो नायन्तना विश्वानि विश्ववेदसो वरूथ्या मनामहेनेहसो व ऊ॒तयः सुऊ॒तयो व यस्माअरासतोक्षयम् जीवातुं च प्रचेतसः मनोर्विश्वस्य घेदिमा आदित्या राय नेहसो व ऊतयः सुऊतयो व ऊतयः परिणो वृणजन्नघा दुर्गाणि रथ्यो यथा श्यामेदिन्द्रस्य शर्मण्यादित्यानामुतावस्य नेहसो व ऊतयः सुऊतयो व ऊतयः परिहृतेदनाजनो युष्मा दत्तस्य बायते देवा अदभ्रमाशबो यमादित्या अहेतनानेहसो वऊ॒तयः सुऊ॒तयो ऊतयः न तं तिग्मं चनत्यजो नद्रासदभि तं गुरु यस्मा उशर्म स आदित्यासो अराध्वमनेहसो वऊ॒तयः सुऊ॒तयो व ऊ॒तयः युष्मे देवा अपिष्मसि युध्यन्त इव वर्मसु यूयं महो न एनसो यू॒यमर्भादुरश्य॒तानेहसो व ऊ॒तयः सुऊ॒तयो॑ व ऊतयः अदितिर्ना ऊरुष्यत्वदितिः शर्म यच्छतु मातामितरस्य रेवतोरियम्णो वरुणस्य चानेहसो व सुऊतयो व ऊ॒तयः यद्देवाः शर्म शरणं यद्बदरम् यदनातुरम् त्रिधातु यद तदस्मासु वियन्तनानेहसो व ऊ॒तयः सुऊतयो व आदित्या अवहि क्षताधिकूलादिवष्पसः सुतीर्थमर्ब्रतो यथा नु नो नेषथा सु॒गमनेहसो व ऊ॒तयः सुऊ॒तयो वऊ॒तयः नेहभद्रं रक्षस्विने नावये नोपया ऊत गवे च भद्रं धेनवे बीरायच च श्रवस्यते नेहसो व ऊ॒तयः सुऊ॒तयो व ऊ॒तयः यदाविर्यदपीच्यं देवासो अस्ति दुष्कृतम् त्रिते तद्विश्वमाप्त्य आरे अस्मद्दधातनानेहसो वऊतयः सु ऊतयो व ऊतयः यच्च गोषु दुःस्वप्न्यम् यच्चास्मे दुहितर्दिवः त्रिताय तद्विभाव्याप्त्याय पराबहानेहसो ऊतयः सुऊतयो वऊतयः निष्कम्बाघा कृणवते स्रजं दुहितर्दिवः त्रिते दुःस्वप्नियम् सर्वमाप्त्ये परिदद्मस्यने॒हसो वऊ॒तयः सुऊ॒तयो॑तयः तदन्याय तदपसे तं भागमुपसे दुषे त्रिताय च द्विताय चोषो दुःस्वप्न्यम् वहानेहसो व सुऊतयो वऊतयः यथा कलां यथा शफं यथा ऋणं सन्नयामसि एवादुःस्वप् सर्वमाप्त्ये सं नेहसो व ऊतयः सुऊतयो व ऊतयः अजैष्माद्यासनाम चा भूमानागसो वयम् उषो यस्माद्दुःस्वप्न्यादभैष्माप तदुच्छत्वनेहसो व ऊतयः ऊतयो व ऊतयः ॐ अजैष्माद्यासनाम चा भूमानागसो वयम् जाग्रत्स्वप्नः सङ्कल्पः पापोऽयं द्विष्मस्तं सरिच्छतु यो नो द्वेष्टि तमृच्छतु हरिः ओ